ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवत महात्म्यम् अथ पंचमोऽध्यायः। सूत उवाच पितरयुपरते तेन जननी ताडिता भृशं क्व वित्तं तिष्ठति ब्रूहि हनिष्ये लत्तया न चेत् इति तद्वाक्यसन्त्रासाद् जनन्या पुत्रदुःखतः कूपे पातकृतो रात्रौ तेन सा निधनं गता। गोकर्णस्तीर्थयात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरी नापि बान्धवः। धुन्धुकारी गृहे तिष्ठत् पञ्चपन्यवधूवृतः अतयुग्रकर्मकर्ता च तत्पोषन् विमूढधे। एकदा कुलटास्तास्तु भूषणान्यभिलिप्सवः तदर्थं निर्गतो गेहात् कामान्धो मृत्युमस्मरन् यतस्ततस्य संहृत्य वित्तं विस्म पुनर्गतः ताभ्यो यच्छत्सु वस्त्राणि भूषणानि कियन्ति च। बहुवित्तचयं दृष्ट्वा रात्रौ नार्यो व्यचारयन् चौर्यं करोत्यसौ नित्यमतो राजा ग्रहीष्यति। वित्तं ऋत्वा पुनश्चैनं मारयिष्यति निश्चितम् अतोऽर्थगुप्तये गूढम् अस्माभिर्किं न हन्यते। निहत्यैनं गृहीत्वार्थं यास्यामो यत्र कुत्रचित् इति ता निश्चयं कृत्वा सुप्तं संबध्य रश्मिभिः पाशं कण्ठे निधायास्य तन्मृत्युमुपचक्रमुः। त्वरितं न ममारासौ चिन्तायुक्तास्तदा भवन् तप्ताङ्गारसमूहांश्च तन्मुखे हि विपुक्षुपः अग्निज्वालातिदुःखेन व्याकुलो निधनं गतः। तं देहं मुमुचुर्गते प्रायः साहसिका स्त्रियः न ज्ञातं तद्रहस्यं तु केनापीदं तथैव च। लोकः पृष्टा वदन्ति स्म दूरं याता प्रियो हि नः आगमिष्यति वर्षेऽस्मिन् वित्तलोभ विकर्षितः। स्त्रीणां नैव तु विश्वासं दुष्टानां कारयेद्बुधः विश्वासो यः स्थितो मूढः स दुःखै परिभूयते। सुधामयं वचो यासां कामिनां रसवर्धनं हृदयं क्षुरधाराभं प्रियः को नाम योषिताम्। संहृत्य वित्तं तायाता कुलटा बहुभर्तृका धुन्धुकारी बभूवाथ महान् प्रेतकुकर्मतः। वात्यारूपधरो नित्यं धावन् दश दिशोऽन्तरं शीतातपपरिक्लिष्टो निराहार पिपासितः। न लेभे शरणं क्वापि हा दैवेति मुहुर्वदन् कियत्कालेन गोकर्णो मृतं लोकादबुद्धयत्। अनाथं तं विदित्वैव गया श्राद्धं चीकरत् यस्मिंस्तीर्थे तु संयाति तत्र श्राद्धं वर्तयत्। एवं भ्रमन् स गोकर्णः स्वपुरं समुपेयिवान् रात्रौ गृहाङ्गने स्वप्तो
मागतो लक्षितः परे। तत्र सुप्तं च विज्ञाय धुन्धुकारी स्वबान्धवं निशीथे दर्शयामास महारौद्रतरं वपुः। सकृन्मेष सक्रुद्धस्ते सकृच्च महिषोऽभवत्। सकृदिन्द्रः सकृच्चाग्निः पुनश्च पुरुषोऽभवत्। वैपरीत्यमिदं दृष्ट्वा गोकर्णो धैर्यसंयुतः अयं दुर्गतिकः कोऽपि निश्चित्याथ तं ब्रवीत्। गोकर्ण उवाच कस्त्वमुग्रतरो रात्रौ कुतो यातो दशामिमां। किं वा प्रेतः पिशाचो वा राक्षसोऽसीति संसनः। सूत उवाच एवं पृष्टस्तदा तेन रुरोदोच्च पुनः पुनः अशक्तो वचनोच्चारे संज्ञामात्रं चकारः। ततोऽञ्जलौ जलं कृत्वा गोकर्णस्तमुदैरयत्। तत्सेकहतपापोऽसौ प्रवक्तुमुपचक्रमे। प्रेत उवाच अहं भ्राता त्वदीयोऽस्मि धुन्धुकारीति नामतः। स्वकीयेनैव दोषेण ब्रह्मत्वं नाशितं मया। कर्मणो नास्ति संख्या मे महाज्ञाने विवर्तिनः। लोकानां हिंसकः सोऽहं स्त्रीभिर्दुःखेन मारितः। ततः प्रेतत्वमापन्नो दुर्दशां च वहाम्यहं। वाताहारेण जीवामि दैवाधीनफलोदयात्। अहो बन्धो कृपासिन्धो भातृमामासु मोचय। गोकर्णो वचनं श्रुत्वा तस्मै वाक्यं थाब्रवीत्। गोकर्ण उवाच त्वदर्थं तु गयापिण्डो मया दत्तो विधानतः। तत्कथं नैव मुक्तोऽसि ममाश्चर्यमिदं महत्। गयाश्राद्धानमुक्तिश्चेत् उपायो नापरस्त्विह। किं विधेयं मया प्रेत तत्त्वं वद सविस्तरम्। प्रेत उवाच गयाश्राद्धसतेनापि मुक्तिर्मे न भविष्यति। उपायं परं कञ्चित् त्वं विचारय साम्प्रतम्। इति तद्वाक्यमाकर्ण्य गोकर्णो विस्मयं गतः। सतश्राद्धैर्न मुक्तिश्चेदसाध्यं मोचनं तव। इदानीं तु निजं स्थानमातिष्ठत्प्रेतनिर्भय। त्वन्मुक्तिसाधनं किञ्चित् दाचरित्ये विचार्य च। धुन्धुकारी निजस्थानं तेनादिष्टस्ततो गतः। गोकर्णश्चिन्तयामास तां रात्रिं तदध्यगात्। प्रातस्तमागतं दृष्ट्वा लोकाः प्रीत्या समागता। तत्सर्वं कथितं तेन यज्जातं च यथा निशि। विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः तन्मुक्तिं नैव ते पश्यन्तः शास्त्रसञ्चयान्। ततः सर्वैर्सूर्यवाक्यं तन्मुक्तौ स्थापितं परं। गोकर्णस्तम्भनं चक्रे सूर्यवेगस्य वै तदा। तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकं। तच्छ्रुत्वा दूरतः सूर्यः स्फुटमित्यभ्यभासत। श्रीमद्भागवतान्मुक्तिः सप्ताहं वाचनं कुरु। इति सूर्यवचः सर्वै धर्मरूपं तु विश्रुतम्।
सर्वे ब्रुवन् प्रयत्नेन कर्तव्यं सुकरं त्विदं गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः तत्र संश्रवणार्थाय देशग्रामा जना ययुः पंगबन्धवृद्धमन्दाश्च तेऽपि पापक्षयाय वै समाजस्तु महान् जातो देवविस्मयकारकः यदैवासनमास्थाय गोकर्णो कथयत्कथाम् स प्रेतोऽपि तदा यातः स्थानं पश्यन्नितस्ततः सप्तग्रन्थियुतं तत्र पश्यत् कीचकमुच्छ्रितम् तन्मूलच्छिदमाविश्य श्रवणार्थं स्थितो यसौ वातरूपे स्थितं कर्तुं शक्तो वंशमाविशत् वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्प्य सः प्रथम स्कन्धतः स्पष्टमाख्यानं धेनुजो करोत् दीनान्ते रक्षिता गाथा तदा चित्रं बभूवः वंशैकग्रन्थिभेदोऽभूत् सशब्दं पश्यतां सताम् द्वितीये अहनि तथा सायं द्वितीये ग्रन्थिभेदनं तृतीये अहनि तथा सायं तृतीये ग्रन्थिभेदनम् एवं सप्तदिनस्यैव सप्तग्रन्थिविभेदनं कृत्वा स द्वादशस्कन्ध श्रवणात्प्रेततां जहौ दिव्यरूपधरो जातस्तुलसीदाममण्डितः पीतवासा घनश्यामो मुकुटिकुण्डलान्वितः ननाम भ्रातरं सद्यो गोकर्णमिति चाब्रवीत् त्वयाहं मोचितो बन्धो कृपया प्रेतकस्मलात् धन्या भागवती वार्ता प्रेतपीडा विनाशिनी सप्ताहोऽपि तथा धन्यः कृष्णलोकफलप्रदः कम्पन्ते सर्वपापानि सप्ताहश्रवणे स्थिते अस्माकं प्रलयं सद्यः कथा चेयं करिष्यति आर्द्रं शुष्कं लघुस्थूलं वाङ्मनः कर्मभिः कृतं श्रवणं विदहेत् पापं पावकः समिधो यथा अस्मिन् वै भारते वर्षे सूरिभिर्देव संसदि अकथाश्राविणां पुंसां निष्फलं जन्म कीर्तितं किं मोहतो रक्षितेन सपुष्टेन बलीयसा अध्रुवेण शरीरेण सुखशास्त्रकथां विना अस्थिस्तम्भं स्नायुबद्धं मांसशोणितलेपितं चर्मावनद्धं दुर्गन्धं पात्रं मूत्रपुरीशयो जराशोकविपाकार्तं रोगमन्दिरमातुरं दुष्पूरं दुर्धरं दुष्टं सदोषं क्षणभङ्गुरं कृमिवीडभस्मसंज्ञान्तं शरीरमिति वर्णितम् अस्थिरेण स्थिरं कर्म कुतोऽयं साधयेन्न हि यत्प्रातः संस्कृतं चान्नं सायं तच्च विनश्यति तदीयरससम्पुष्टे काये कानाम नित्यदा सप्ताहश्रवणाल्लोके प्राप्यते निकटे हरिः अतो दोषनिवृत्त्यर्थमेतदेव हि साधनम् बुद्बुदा इव तोयेषु मशका इव जन्तुषु जायन्ते मरणायैव कथाश्रवणवर्जिता जडस्य शुष्कवंशस्य
यत्र ग्रन्थे विभेदनं चित्रं किमु तदा चित्त ग्रन्थिभेदकथाश्रवात् भिद्यते हृदयग्रन्थे छिद्यन्ते सर्वसंशया क्षीयन्ते चास्य कर्माणि सप्ताहश्रवणे कृते संसारकर्दमालेप प्रक्षालनपटीयसि कथातीर्थे स्थिते चित्ते मुक्तिरेव बुधे स्मृता एवं ब्रुवति वै तस्मिन् विमानमागमत्तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरदीप्तिमण्डलम् सर्वेषां पश्यतां भेजे विमानं धुन्धुलिसुतः विमाने वैष्णवान् वीक्ष्य गोकर्णो वाक्यमब्रवीत् गोकर्ण उवाच अत्रैव बहवः सन्ति श्रोतारो मम निर्मला आनीतानि विमानानि न तेषां युगपत्कुतः श्रवणं समभागेन सर्वेषामिह दृश्यते फलभेदः कुतो जातः प्रब्रुवन्तु हरिप्रिया हरिदासा ऊचुः श्रवणस्य विभेदेन फलभेदोऽत्र संस्थितः श्रवणं तु कृतं सर्वं न तथा मननं कृतं फलभेदस्ततो जातो भजनादपि मानद सप्तरात्रमुपोष्यैव प्रेतेन श्रवणं कृतं मननादि तथा तेन स्थिरचित्ते कृतं भृशम् आढ्यं च हतं ज्ञानं प्रमादेन हतं श्रुतं संदिग्धो हि हतो मन्त्रो व्यग्रचित्तो हतो जपः अवैष्णवो हतो देशो हतो श्राद्धमपात्रकम् हतमश्रोत्रिये दानम् अनाचारं हतं कुलम् विश्वासो गुरुवाक्येषु स्वस्मिन् दीनत्वभावना मनोदोषजयश्चैव कथायां निश्चला मतिः एवमादिकृतं चेत् स्यात् तदा वै श्रवणे फलं पुनः श्रवान्ते सर्वेषां वैकुण्ठे वसतिर्ध्रुवम् गोकर्ण तव गोविन्दो गोलोकं दास्यति स्वयं एवमुक्त्वा ययुः सर्वे वैकुण्ठं हरिकीर्तना श्रावणे मासि गोकर्णः कथामुचे कथा पुनः सप्तरात्रवतीं भूयः श्रवणं तय कृतं पुनः कथा समाप्तौ यज्जातं श्रूयतां तच्च नारद विमानैः सह भक्तैश्च हरिराविर्बभूवः जय शब्दा नमः शब्दास्तत्रासन् बहवस्तदा पाञ्चजन्यध्वनिं चक्रे हर्षात् तत्र स्वयं हरिः गोकर्णं तु समालिङ्ग्य करोत्स्वसदृशं हरिः श्रोत्रिण्यान् घनश्यामान् पीतकौशेयवाससः किरीटिनः कुण्डलिनस्त तथा चक्रे हरेच्छनात् तद्ग्रामे ये स्थिता जीवा आश्वचाण्डालजातयः विमाने स्थापितास्तेऽपि गोकर्ण कृपया तदा प्रेषिता हरिलोके ते यत्र गच्छन्ति योगिनः गोकर्णेन स गोपालो गोलोकं गोपवल्लभं कथाश्रवणतः प्रीतो निर्ययो भक्तवत्सलः।
अयोध्यावासिनः पूर्वं यथा रामेण संगता तथा कृष्णेन ते नीता गोलोकं योगी दुर्लभम् यत्र सूर्यस्य सोमस्य सिद्धानं न गति कदा तं लोकं हि गतास्ते तु श्रीमद्भागवत श्रवात् ब्रूमोऽत्र ते किं फलवृन्दमुज्ज्वलं सप्ताहयज्ञेन कथासु सञ्चितं कर्णेन गोकर्णकथाक्षरो ये पीतस्य ते गर्भगतान् भूयः वाताम्बुपर्णसनदेहशोषणैस्तपोभिरुग्रैश्चिरकालसञ्चितैः योगैश्च संयान्ति न तां गतिं वै सप्ताहगाथा श्रवणेन यान्ति याम् इतिहासमिमं पुण्यं शाण्डिल्योऽपि मुनीश्वरः पठते चित्रकूटस्थो ब्रह्मानन्दपरिप्लुतः आख्यानमेतत्परमं पवित्रं श्रुतं सुकृद्वैविदहेदघौघं श्राद्धे प्रयुक्तं पितृतृप्तमापहेन् नित्यं सुपाठादपुनर्भवं च नित्यं सुपाठादपुनर्भवं च। ओम श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये गोकर्ण मोक्ष वर्णनो नाम पंचमोत्सवः। श्री राधा कृष्णार्पणम्।